लिङ्गमूर्तिं शिवं स्तुत्वा गायत्र्या योगमवाप्तवान् निर्वाणं परमं ब्रह्म वसिष्ठोऽन्यच्च शङ्करात्। नमः कनकलिङ्गाय वेदलिङ्गाय वै नमः। नमः परमलिङ्गाय व्योमलिङ्गाय वै नमः। नमः सहस्रलिङ्गाय वह्निलिङ्गाय वै नमः। नमः पुराणलिङ्गाय श्रुतलिङ्गाय वै नमः। नमः पाताळलिङ्गाय ब्रह्मलिङ्गाय वै नमः। नमो सहस्रलिङ्गाय सप्तद्वीपोर्ध्वलिङ्गिने। नमः सर्वात्मलिङ्गाय सर्वलोकाङ्गलिङ्गिने। नमस्त्वव्यक्तलिङ्गाय बुद्धिलिङ्गाय वै नमः। नमोऽहङ्कारलिङ्गाय भूतलिङ्गाय वै नमः। नमः इन्द्रियलिङ्गाय नमस्तन्मात्रलिङ्गिने। नमः पुरुषलिङ्गाय भावलिङ्गाय वै नमः। नमो रजोर्ध्वलिङ्गाय सत्त्वलिङ्गाय वै नमः। नमस्ते भवलिङ्गाय नमस्त्रैगुण्यलिङ्गिने। नमो नागतलिङ्गाय तेजोलिङ्गाय वै नमः। नमो वायुर्ध्वलिङ्गाय श्रुतिलिङ्गाय वै नमः। नमोऽध्वर्वलिङ्गाय सामलिङ्गाय वै नमः। नमो यज्ञाङ्गलिङ्गाय यज्ञलिङ्गाय वै नमः। नमस्ते तत्त्वलिङ्गाय देवानुगतलिङ्गिने। दिशनः परमं योगमपत्यं मत्समं तथा ब्रह्म चैवाक्षयं देवा समं चैव परमं विभो। अक्षयत्वं च वंशश्च धर्मे च मतिमक्षयाम्